आरम्भं करोतु। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ गुरुपूर्णिमा प्रणामः महोदय। सर्वेभ्यः गुरुपूर्णिमा पर्वणः शुभाशयाः। अद्य वयम् अस्माकं गुरूणां प्रार्थयित्वा कक्षाम् आरम्भयामः। तेषां कृपया एव वयं किञ्चित् किञ्चित् ज्ञानं प्राप्नुमः। अस्तु। विषयद्वयमस्ति। आगस्ट् मासस्य प्रथम-द्वितीयवासरे कृत्तिका महोदया निजन्तं पाठयति। तदनन्तरं तृतीय-चतुर्थवासरे अखिला महोदया सनादिप्रत्ययः पाठयिष्यति। अहम् ईमेल् प्रेषयिष्यामि अस्मिन् विषये। पश्यन्तु। अस्तु, वयं समासानां विषये समासानाम् अधीतवन्तः। अन्वयरचना, रघुवंशस्य अन्वयरचनाम् अपि सम्यक् प्रचलति इति अहं मन्ये। सुभाषितानि गृहकार्यरूपेण मया दत्तमस्ति। 4 सुभाषितानि एव अवशिष्यते। अग्रे गृहकार्यरूपेण दास्यामि। तदनन्तरं तद्धितप्रत्ययः, अलङ्कारः, छन्दः एव अवशिष्यते। तान् प्रायः सेप्टेम्बर्-अक्टोबर् मासे वयं समापयामः। नवम्बर् मासे प्रायः रामनारायण महोदय प्रति कोविदपुस्तकात् प्रति पुस्तकस्य अन्ते केचन विषयाः सन्ति संस्कृतवाङ्मयस्य विषये। प्रायः सः पाठयिष्यति अक्टोबर् मासे, नवम्बर् मासे। डिसेम्बर् जनवरी मासे वयं पुनरवलोकनं कुर्मः। जनवरी मासस्य अन्ते परीक्षा अस्ति। एषा मम आलोचना अस्ति। मध्ये मध्ये प्रति मङ्गलवासरे वयं अभ्यासवर्गमपि चालयामः। तद्वारा परीक्षार्थं सर्वे सिद्धाः भवन्ति इति मन्ये। अस्तु, प्रश्नाः सन्देहाः सन्ति वा? महोदय, कथं पञ्जीकरण कोविड् परीक्षायाः करणीयम्? अहमपि न जानामि। पृष्ट्वा वक्ष्यामि। आम्। यथा सर्वे भवन्तः
शिक्षापरीक्षार्थं पञ्जीकरणं कृतवन्तः, तथा एव भविष्यति इति अहं चिन्तयामि। कदा? जुलै मासे? न, जुलै मासे अस्ति परीक्षा, जनवरी मासे अपि अस्ति। वयं तु जनवरी मासे स्वीकुर्मः। तस्य पञ्जीकरणं प्रायः जुलै अनन्तरं भविष्यति। आम्। हा, अहं पृष्ट्वा वक्ष्यामि। अस्तु। धन्यवादः। अस्तु। क्षम्यतां वा, गत वा। अभ्यासवर्गस्य द्वे शङ्का आसीत्। ईमेल् मङ्गला अहं प्रेषयिष्यामि महोदय। प्रेषयतु, प्रेषयिष्यतु। अहं मया न कृतं, क्षम्यताम्। चिन्ता नास्ति, प्रेषयिष्यतु, नो चेत् कक्षायाः अन्ते पृच्छतु। अस्तु। अद्य वयं व्याकरणांशाः इति न पठिष्यामः। एकवासरं विरामं स्वीकुर्मः। अद्य श्लोकद्वयं, रघुवंशात् श्लोकद्वयं पश्यामः। द्वयोः अन्वयरचनां कुर्मः। गतसप्ताहे किं दृष्टवन्तः वयं रघुवंशे? किम् अभवत्? कोऽपि स्मरति वा? कुम्भोदरः हम्म। वदति, हम्म। अवदत् एकस्मिन् समये वनगजेन हम्म। देवदारुवृक्षस्य हानिः अकरवम्। तदर्थं पार्वती खेदम् अनुभूतवती। अनुभवति स्म। तदर्थं किं यदा यस्याः पुत्रः पुत्रस्य दुःखः द्रष्टुं सा दुःखम् अनुभवति, तदेव सा दुःखम् अनुभवति। उत्तमम्, उत्तमम्। तदनन्तरं कथायां किं भवति इत्युक्ते, शिवः पार्वत्याः दुःखं दृष्ट्वा कुम्भोधरं वृक्षस्य रक्षणार्थं नियमितवान्। कुम्भोदरस्य सिंहरूपं दत्त्वा वदति, त्वं वृक्षस्य रक्षां करोतु इति। भोजनार्थं यः कोऽपि मृगः अत्र आगच्छति, तं खादयतु इति अपि शिवः कुम्भोदरम् उक्तवान्। तदनन्तरं किं भवति इति अद्यतन श्लोके पश्यामः। मध्ये मध्ये ये श्लोकाः वयं न पठामः, तान् कृपया स्वयं पठितुं प्रयत्नं कुर्वन्तु। श्लोकाः बहु सुन्दराः सन्ति। केवलं व्याकरणार्थमेव वयं न पठामः किल, रसानुभूति अपि स्वीकर्तुं पठामः संस्कृतं। कालिदासस्य श्लोकेषु बहु सुन्दरता दृश्यते। एकं वदन्ति किल जनाः, उपमा कालिदासस्य इति वदन्ति किल। वयं दृष्टवन्तः अपि, बहुवारं सः उपमानं करोति। तत् द्रष्टुं शक्नुमः। भाषायाः सौन्दर्यमपि सः प्रदर्शयति। अतः ये श्लोकाः वयं न कक्षायां पठामः, तान् स्वयं पठन्तु।
रसानुभूतिम् अपि प्राप्नुवन्तु प्राप्नोति अस्तु अग्रे सरामः अद्य चतुर्विंशतितम पञ्चचत्वारिंशत्तम श्लोकयोः अन्वयरचनां कुर्मः इदानीमपि सिंहः एव वदति शिवः मम कृते भोजनार्थं यः मृगः गुहायाः समीपम् आगच्छति तं खादतु इति अनुमतिं दत्तवान् तदनन्तरं सः वदति कः कर्तुम् इच्छति अद्य रुक्मिणी महोदय भवती कर्तुं शक्नोति वा अद्य आरोग्यं सम्यक् अस्ति वा रुक्मिणी महोदय न श्रूयते अहं सम्यक् अस्मि अहं कर्तुमिच्छामि महोदय अहं कर्तुमिच्छामि अहं सम्यक् अस्मि धन्यवादः पठतु सत्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यदशक्यरक्षं न तदृशः शस्त्रभृतां क्षिणोति उत्तमम् एतत् पदं पुनः पठतु यदशक्यरक्षम् सर्वं पठतु सत्वं निवर्तस्व विहाय लज्जां सत्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यद् अशक्यरक्षं न तदृशः शस्त्रभृतां क्षिणोति उत्तमम् सत्वं निवर्तस्व विहाय लज्जां गुरोर्भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्षं यत् अशक्यरक्षं न तद्यशः तद् यशः शस्त्रभृतां क्षिणोति उत्तमम् सामान्य अर्थः अस्ति सिंहः अग्रे वदति यथा मया उक्तं शिवेन मम कृते वरमस्ति अतः एव भवान् किमपि निवारयितुं न शक्नोति भवान् तु बाणं स्वीकर्तुम् इष्टवान् परन्तु भवतः हस्तं स्थगितं यतः शिवस्य अनुग्रहमस्ति मम कृते अतः भवान् लज्जां न अनुभवतु लज्जां त्यक्त्वा भवान् गुहायाः निवर्तस्व निर्गच्छतु गुहां विहाय गृहं गच्छतु भवान् तु गुरोः दर्शितशिष्यभक्तिः भवतः गुरुभक्तिः बहुवारं भवान् प्रदर्शितवान् धेनोः सेवां कृत्वा शिष्य भक्तिः भवान् प्रदर्शितवान् अतः गुरुभक्तिः इट्स् अ समास वेट् अतः भवान् लज्जां त्यक्त्वा अतः निर्गच्छतु यत् वस्तु शस्त्रेण रक्षितुं न शक्यते तस्य अरक्षं करणेन
किमपि भवतः यशः न क्षिणोति इति साधारण अर्थः। पठतु एकवारम्। सामान्यार्थः एषा धेनुः मम भोजनं यदि आयुधेन रक्षितवस्तोः रक्षणं न शक्यं तर्हि आयुधधारिणः कीर्तिः न नाशयति। त्वं गुरुभक्तिं प्रदर्शितवान् अतः लज्जां विना निर्गच्छ। अवगतं वा? अवगतं महोदय। सर्वेभ्यः अवगतं वा? पदविच्छेदं करोतु। स त्वं निवर्तस्व विहाय प्रथमपदं किं? सः सः त्वं निवर्तस्व विहाय लज्जां गुरोः भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यद् अशक्यरक्षं न तद् यशः शस्त्रभृतां क्षिणोति। सः त्वं निवर्तस्व विहाय लज्जां गुरोः भवान् दर्शितशिष्यभक्तिः शस्त्रेण रक्ष्यं यत् अशक्यरक्षं न तत् यशः शस्त्रभृतां क्षिणोति। सन्धि विच्छेदं करोतु। सः विसर्गलोपः। किमर्थं? किमर्थं व्यञ्जनम् अस्ति नेक्स्ट् पदे। एवं नियमः कः? ओ गाड् नियमः न स्मरामि महोदय। कोऽपि स्मरति वा? सकारात् परं सकार सः एषः पदे परे अकारं विहाय अन्यपदानि सन्ति चेत् लोपः भवति। उत्तमं। यदि पूर्वपदे सः एषः अस्ति चेत् उत्तरपदे अकारं विहाय अन्य कोऽपि वर्णात् आरम्भं भवति तस्य तदा विसर्गस्य लोपः भवति। अस्तु, अत्र लोपः। अनन्तरं त्वम् अनुस्वारसन्धिः निवर्तस्व क्रियापदमस्ति। I'm sorry, what person? निवर्तस्व इति क्रियापदमस्ति इति। क्रियापदमस्ति। विहाय लज्जाम् अगेन अनुस्वारसन्धिः गुरोः विसर्गस्य रेफादेशः भवान् दर्शित शिष्यभक्तिः शस्त्रेण रक्ष्यम् अनुस्वारसन्धिः यत् जस्त्वसन्धिः and then अशक्य रक्षम् अनुस्वारसन्धिः न तद् यशः जस्त्वसन्धिः शस्त्रभृताम् अनुस्वारसन्धिः क्षिणोति क्रियापदम्। उत्तमम्। सः त्वं विसर्गस्य लोपः। त्वं निवर्तस्व लज्जां गुरोः रक्षं यत् अशक्यरक्षं न अत्र सर्वत्र अनुस्वारसन्धिः गुरोः भवान् विसर्गस्य रेफः यत् अशक्यरक्षं जस्त्वं तत् यशः जस्त्वम्। अग्रे अस्तु। सः तद् दकारान्त पुल्लिङ्गः तद् शब्दः प्रथमा विभक्ति एकवचनं। तत् दकारान्त पुल्लिङ्ग। Then it दिलीपः
आम्, अत्र दिलीपस्य विषये अस्ति। अग्रे and then tvam yushmad युष्मद् तकारान्त पुल्लिङ्गः युष्मद् शब्दः गच्छतु द्वितीया विभक्ति एकवचनं द्वितीया विभक्ति प्रथमा विभक्ति एकवचनं प्रथमा विभक्ति रूपाणि कानि त्वं त्वं यूयं ब्रेन फॉग चिन्ता नास्ति स्मरति वा त्वं युवां यूयं त्वं युवां यूयं द्वितीया विभक्तौ त्वां त्वां यूयं no त्वां युवां युवां नौ युष्मान्नः उत्तमम् अस्मद् युष्मत् शब्दयोः द्वितीया विभक्ति चतुर्थी विभक्ति षष्ठी विभक्तयोः रूपद्वयं सन्ति उत्तमं महोदय अत्र त्वं कस्य विषये अस्ति दिलीपस्य विषये एव अस्ति अत्र सः अस्ति दिलीपस्य विषये त्वम् अपि दिलीपस्य विषये अस्ति सः त्वं किमर्थम् एवम् अस्ति भेदः अस्ति सिंहः दिलीपं प्रति उक्तवान् त्वम् इति सः यशः शस्त्रभृतां no सः इस् दर्शितशिष्यभक्तिः अत्र अर्थं दृष्ट्वा वदतु त्वम् अर्थं दृष्ट्वा अशक्तः सः इस् अशक्तः असि त्वम् अशक्तः त्वम् अत्र सः इति त्वम् इत्यस्य विवरणमस्ति ईदृशः त्वम् अशक्तः त्वम् नो चेत् सः त्वम् so it's like a विशेषणं विशेषणत्वेन अस्ति अत्र साधारणतया वयं यदा सः पश्यामः नो चेत् त्वं पश्यामः सः त्वम् इति साधारणतया न पश्यामः परन्तु उपयुज्यते संस्कृते एकं बहु प्रसिद्धम् अस्ति किल सोऽहम् इति सः अहम् एवं सो अत्र सः इत्युक्ते अशक्तः दिलीपस्य विवरणं दीयते इतः पूर्वं सः अशक्तः अभवत् शस्त्रं प्रयोगं न कर्तुं शक्नोति धेनोः रक्षणमपि न कर्तुं शक्नोति अतः सः अशक्तः नो चेत् उपायहीनः तादृशः त्वं दिलीपः एवं पठनीयम् अवगतम् निवर्तस्व निवर्तस्व क्रियापदं वर्त् धातुः नि उपसर्गः this is oh my god मध्यम पुरुषः एकवचनं लकारं पठ गच्छ एतत् सर्वं लकारः I forget the names महोदय I'm really कोऽपि जानाति वा प्रयत्नं कर्तुं
लोट् लकार मध्यम एक लोट्लकार उत्तमम् नी उपसर्गः वृत् धातोः कर्तरी प्रयोगे लोट् लकारः आत्मनेपदी अस्ति मध्यमपुरुष एकवचनं प्रतिगच्छ निर्गच्छ इति पर्यायपदानि क्षम्यतां महोदय हाँ। सकार दकारान्त शब्द सः दकार अनन्तरं टाइप अनन्तरं विहाय विहाय इस अव्ययम् हा धातुः actually but vi upasargah it's कीदृशं पदं lyab pratyaya व्याकरणं जगन् न स्मरामि महोदय अर्थः कः विना विना न त्यक्त्वा विसृज्य लज्जा त्यक्त्वा लज्जा ल्यबन्तं पदमस्ति वि उपसर्गः हा धातुः अव्ययम् अस्ति लज्जाम् आकारान्त स्त्रीलिंग द्वितीया विभक्ति एकवचनं संस्कृते अहं पर्यायपदं न जानामि जानाति वा लज्जाम् एकं सुभाषितं वयं पठितवन्तः दम्भेन लोभेन भिया रिया श्रिया क्रिया इत्युक्ते लज्जा श्री अस्तु ह्रियं द्वितीयान्तं पदमस्ति अतः श्रियं कोशे पदानि सन्ति त्रपां व्रीडां मन्दास्यं मन्दाक्षं लज्जां गुरोः गुरोः उकारान्त पुल्लिंग गुरु शब्दः षष्ठी विभक्ति एकवचनं अत्र कस्य प्रसङ्गः अस्ति गुरोः इस् वसिष्ठस्य भवान् भवत् शब्दः प्रथमा विभक्ति एकवचनं प्रथम पुरुषः प्रथमा विभक्ति प्रथमा विभक्ति भवती अग्रे कर्तुम् इच्छति वा अनन्तरं इच्छामि महोदय परन्तु आमां चिन्ता नास्ति I would like to do this avyayam, I mean this Darshita Sishya Bhakti. चिन्ता नास्ति भवती विरामं स्वीकरोतु अग्रे स्वास्थ्यं यदि सम्यक् भवति चेत् अग्रिमश्लोकं करोतु राजश्री महोदय भवान् भवत् शब्दं तकारान्त पुल्लिंग भवत् शब्दं प्रथमा एकवचनं भवान् कस्य विषये अस्ति राजायाः राज्ञः दिलीपः अग्रे दर्शितशिष्यभक्तिः दर्शितशिष्यभक्ति शब्दः इकारान्त स्त्रीलिंग दर्शितशिष्यभक्ति शब्दः अत्र
भवान् दर्शित शिष्यभक्तिः अस्ति इति अस्ति अर्थः। इकारान्त पुल्लिङ्गं भवति वा? अतः कीदृशः समासः अस्ति अत्र? दर्शित शिष्यभक्तिः। भवान् दर्शित शिष्यभक्तिः अस्ति। शिष्यस्य भक्तिः शिष्यभक्तिः। दर्शित टेक इट इन अ मोर सिंपलर वे। अत्र भक्तेः विषयम् अस्ति वा? अहं वाक्यरूपेण वदामि किल, भवान् दर्शित शिष्यभक्तिः अस्ति। बहुव्रीहिः भवति। बहुव्रीहिः अस्ति, अतः स्त्रीलिङ्गपदं नास्ति, पुल्लिङ्गपदम् अस्ति। दर्शितः शिष्यभक्तिः येन सह। दर्शिता शिष्यभक्तिः इति स्त्रीलिङ्गपदं, दर्शिता शिष्यभक्तिः येन सह। उत्तमम्। अर्थः कः? येन भक्तिं प्रकटीकरोति, शिष्यभक्तिं प्रदर्शयति, प्रदर्शयति। प्रदर्शितं येन प्रदर्शितम् अस्ति। सत्यम्। उत्तमम्। इकारान्त पुल्लिङ्ग दर्शित शिष्यभक्ति शब्दस्य प्रथमा विभक्ति एकवचनं प्रदर्शित सेवा भावः। शस्त्रेण अवगतं वा? एतस्य पदस्य विवरणम् अर्थं सर्वेभ्यः अवगतं वा? He by whom the Shishya Bhakti has been demonstrated. So Shishya Bhakti is the bhakti that a Shishya has to display. So he by whom the bhakti that has to be displayed by the Shishya has been displayed is Darshita Shishya Bhakti. Avagatam? Agre. शस्त्रेण अकारान्त नपुंसकलिङ्गं वा? शस्त्र शब्द तृतीया एकवचनं। तृतीया एकवचनं। पर्यायपदं? शस्त्रेण अस्त्रेण वा? अस्त्रेण। अग्रे आयुधेन। रक्ष्यम्। रक्ष्यं कर्मणि अस्ति। अत्र कर्मणि अस्ति वा? रक्ष्यं यत् कथं कर्मणि? शस्त्रेण रक्ष्यम्। अस्तु। कर्तरि अस्ति चेत् रक्ष्यम् इत्युक्ते प्रत्ययः अस्ति महोदय। यत् रक्षणीयं तद् वा? सत्यं, यत् रक्षणीयं तत् रक्ष्यम् इति अस्ति। सत्यम्। अकारान्त नपुंसकलिङ्ग रक्ष्य शब्दं प्रथमा एकवचनम्। उत्तमम्, उत्तमम्। यत् यस्य रक्षां यत् रक्षणीयं तत् रक्ष्यं, शस्त्रेण रक्षम् अस्ति कर्मणि प्रयोगे। उत्तमम्। रक्षितुम् अर्हम्, अतः कर्मणि अस्ति, अतः प्रथमा विभक्तिरूपम्। यत् दकारान्त पुल्लिङ्ग तकारान्त पुल्लिङ्ग यत् शब्दं पुल्लिङ्गं वा? नपुंसकलिङ्ग एकवचनं, प्रथमा एकवचनं। पुल्लिङ्ग अस्ति चेत् यः यः भवति।
दकारान्त नपुंसकलिङ्ग यत् शब्दस्य प्रथमा एकवचनं यत् एव अशक्य रक्षम् अशक्य रक्षम् तदपि अकारान्त नपुंसकलिङ्ग अशक्य रक्ष शब्दः द्वितीया भवति वा तत्र द्वितीया प्रथमा एव अर्थः कः अशक्य रक्षणं कर्तुम् अशक्यः यत् शस्त्रेण रक्ष्यं तत् अशक्यरक्षम् अस्ति चेत् शस्त्रभृतां यशः न क्षिणोति एवं पठितव्यम्. So that which has to be protected by a shastra, if it cannot be protected, then the person who has the weapon shastra bhutam tasya yashaha na kshinoti atah bhavan nivartasva nirgachatu. अवगतं वा? आम् महोदय. रक्षितुम् अशक्यं यथा भवत्या उक्तं न अव्ययं तत् दकारान्त नपुंसकलिङ्ग तद् शब्दं प्रथमा एकवचनं तत् एव यशः सकारान्त नपुंसकलिङ्ग प्रथमा एकवचनं यशः प्रातिपदिकं किं? यशस् सकारान्तं सकारान्त यशस् शब्दः अत्र शस्त्रेण यत् शस्त्रेण रक्षम् अरक्ष्यं भवति चेत् यशः न क्षिणोति. सकारान्त नपुंसकलिङ्ग यशस् शब्दः प्रथमा एकवचनं द्वितीया एकवचनं यशः न क्षिणोति. अत्र यशस् शब्दस्य प्रथमा द्वितीया रूपाणि कानि? यशः यशसि यशांसि यशः यशसि यशांसि. उत्तमं. कीर्तिं वैभवं शस्त्रभृतां भृतां स्त्रीलिङ्गपदं वा द्वितीया अस्ति अत्र शस्त्रभृतः शस्त्रभृतां. भृत् इत्युक्ते शस्त्रभृत् शस्त्रं करोति इत्युक्ते कृत् भृत् न जानामि महोदय. कोऽपि जानाति वा? भृत् रक्षणं करोति. हू भृत्? भर्त्सयति वा? बिभर्ति. अतः कीदृशः समासः? उपपदसमासः. शस्त्रं विग्रहं वदतु. शस्त्रं बिभर्ति इति शस्त्रभृत्. उत्तमं. स्त्रीलिङ्गमस्ति वा? विभक्तिः का विभक्तिः? शस्त्रभृतां शस्त्रभृतः स्त्रीलिङ्गं वा? अत्र पुल्लिङ्गं भवति किल? पुल्लिङ्गमेव. आम् षष्ठी एकवचनं षष्ठी बहुवचनम् आं नाम् आगच्छति चेत् षष्ठी बहुवचनं प्रायः. आयुधधारिणाम् अग्रे क्षिणोति धातु न जानामि महोदय. क्षिणोति
लट्लकार प्रथमपुरुष एकवचनं शिणोति इत्युक्ते न तस्य doesn't reduce नाशयति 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 चिनोति इत्युक्ते नाशयति ओ अच्छा न अत्र अस्ति अस्तु कोऽपि धातुः जानाति वा शी धातु शी ची शी धातुः परस्मैपदी धातोः बहूनि पदानि सन्ति कोऽपि स्मरन्ति वा नाशनं हीनं न क्षिपणं क्षेपणं क्षिपति एतत् सर्वम् अस्ति किल न वा क्षिपति क्षिपति अन्यत्र धातुः क्षिप् धातु क्षम्यतां क्षिप् धातुः अस्तु मम दोषः अस्तु अग्रे समासान् करोतु महोदय समस्तपदानि कानि दर्शित शिष्यभक्तिः शस्त्रभृतम् अशक्य रक्ष्यम् शस्त्रभृतां दर्शित शिष्यभक्तिः भवत्या कृतं एकवारं वदतु दर्शिता शिष्यभक्तिः येन सह कीदृशः समासः तृतीयार्थ समानाधिकरण बहुव्रीहि शिष्यभक्तिः शिष्यस्य भक्तिः शिष्यस्य भक्तिः षष्ठी तत्पुरुष अशक्यरक्षम् अशक्यस्य रक्षम् अशक्येन रक्षम् न अत्र अ इति आगच्छति अच्छा अशक्य न शक्यम् अशक्यम् तत्पुरुष न न न न शक्यम् अशक्यं कीदृशः समासः तत्पुरुष अनन्तरम् अशक्य रक्षम् न वदतु वदतु न शक्य अशक्य न महोदय न कोऽपि प्रयत्नं कर्तुम् इच्छति वा अशक्यं रक्षं कर्मधारया What is the meaning here, Mahoday? अशक्यम् अत्र पश्यतु अशक्या न शक्या नैतत्पुरुषः अनन्तरम् अशक्या रक्षा यस्य तत् रक्षा इति स्त्रीलिङ्गपदमस्ति अशक्या रक्षा यस्य तत् that which cannot be protected परन्तु how it is bahuvrihi mahodaya so atra we are talking about something else that cannot be protected. We are not talking about raksha itself, are we? We are not talking about the rakshana karyam itself, and we are not talking about the possibility. We are talking about something else that whose protection is not possible. So you're talking about rakshyam actually. You're talking about rakshyam. So that, I mean, is that a viseshanam to rakshyam? Yat
Raksham, Okay, okay. tat shastrena ashakya raksham. That which must be protected Okay. cannot be protected by a shastra. So atra raksha iti strilinga padam asti, ataha ashakya asti, ataha nai tat purushe na shakya ashakya iti agacchati. Ataha sometimes we should do the samasta padam first and then do the component. Maybe it is easier that way. एतत् अवगतं वा राजश्री महोदय? आं महोदय। रोहिणी महोदय? प्रशांत महोदय? But this tat for whom they are using this tat one? That which it's a general concept that the lion is talking about. So what he is saying is, you have displayed the whatever a Shishya has to do towards the Guru. You have shown your bhakti towards the Guru. That has been displayed by you many times. So now you can go from the cave without feeling ashamed. So that is applicable to Dilipa. Then he talks about a general rule. That which cannot be protected by a Shastra, that which must be protected by a Shastra, if it cannot be protected, then it is no shame. There is no shame in that action. So that's a general rule. He's talking about general rule. So yat tat, there it applies to whatever it is that needs to be protected but which cannot be protected for whatever reason. Avagatam? Yes, Mother. Agre. Shastra Bhrutam. शस्त्रं बिभर्ति इति शस्त्रभृत् तेषां तेषाम् उपपदसमासः। अत्र बिभर्ति इति पदस्य भ्रू धातुः अस्ति। बिभर्ति इति लट्लकार परस्मै पदी प्रथमा एकवचनरूपमस्ति। अस्तु, प्रश्नान् पृच्छतु। Mahodaya, can I see the meanings? Very complicated. अत्र वाक्यत्रयम् अस्ति। अहं पुनः वक्ष्यामि। अत्र वाक्यत्रयम् अस्ति। सः त्वं लज्जां विहाय निवर्तस्व. You leave your shame aside and go away. गुरोः भवान् दर्शित शिष्य भक्तिः अस्ति. So atra asti iti adhyahrutam asti. So you are a person who has demonstrated the bhakti that a shishya has to demonstrate towards his guru. So that is the second vakya. So those two apply to Dilipa. The third vakya is the general vakya. It's a general rule that the Simha is telling Dilipa so as to pacify him, so as to make him not feel so ashamed about his inability to protect Nandini. So there he says that which cannot be protected, if it cannot be protected by people who have ayudhas, by that action, because it's beyond your control, by that action or inaction, those people's or that person's fame, yashaha, khyati, does not reduce, na kshinoti. So why is saying this general rule here? Why?
will not feel ashamed and he can leave the परन्तु किमर्थं दिलीपः अशक्यमस्ति रक्षणां दातुं किमर्थं सः अशक्यमस्ति? शिवस्य वरेण सिंहः रक्षितः. So he is incapable because of Shiva, right? The Shiva has said, whoever comes to the cave, you can eat. So it is his food now, the Simha's food. So that is why the King Dilipa cannot do anything to the Simha. Otherwise, Shiva's varam will go waste. So that is not possible. So that It is not under Dilipa's control. Uttama. It is beyond Dilipa's control. Satyam. अत्र वाक्यत्रयमस्ति निवर्तस्व दर्शितशिष्यभक्तिः अस्ति इति द्वितीय क्रियापदमस्ति अध्याहृतमस्ति तृतीयं क्षिणोति इति अस्ति. It's almost in a sentence form already. कः निवर्तस्व कः निवर्तस्व त्वं निवर्तस्व कीदृशं त्वं सः त्वं कीदृशं त्वं वा कीदृशः त्वं सः त्वं किं कृत्वा निवर्तस्व विहाय निवर्तस्व किं विहाय निवर्तस्व लज्जां विहाय निवर्तस्व. किं विहाय साधु एव लज्जा स्त्रीलिङ्गपदमस्ति कामपि साधु एव किं साधु एव. We have seen this in the past. कः निवर्तस्व त्वं कीदृशः त्वं सः त्वं किं कृत्वा विहाय कां विहाय अथवा किं विहाय लज्जां विहाय. अस्ति क्रियापदं कः अस्ति भवान् अस्ति किम् अस्ति दर्शित शिष्यभक्तिः अस्ति किं वै किं. This is द्वितीय, right? No, this is प्रथमा. बहुव्रीहि समासः. अस्तु अस्तु. कीदृशः अस्तु. प्रथमा एकवचनरूपं. कीदृशः भवान् दर्शित शिष्यभक्तिः भवान् कस्य दर्शित शिष्यभक्तिः गुरोः कस्य दर्शित शिष्यभक्तिः गुरोः. सत्यम् उत्तमं. तावदेव. इदानीं क्षिणोति इति स्वीकरोतु. न क्षिणोति भवति. किं न एकनिमिषं महोदय. चिन्ता नास्ति. केन न कं न क्षिणोति रक्ष्यं न. अत्र स्मरतु रक्षम् अशक्यरक्षं नपुंसकलिङ्गपदानि. कं न क्षिणोति क्षिणोति न नाशयति. किं न नाशयति. यशः. अस्तु. किं न नाशयति यशः न नाशयति. देन् केन नाशयति न यशः न नाशयति. अशक्यरक्षं वै केन शस्त्रेण तृतीया न महोदय. न एवं न.
किं न क्षिणोति यशः, क्षम्यतां, किं न क्षिणोति यशः न क्षिणोति। तदनन्तरं कोऽपि अन्य कोऽपि प्रयत्नं कर्तुम् इच्छति वा? कस्य यशः तद् यशः, तस्य यशः should be that way. कस्य No, tad yashah is, did we do the samasam for that too? Yeah, we did that. Should we do that? कृतं भवति। Okay, anyway, so Chinoti comes. We did that. No, we did tasya. We did. There is no tasya. What? No. Tasya tad yashah. Tad yashah is samastapadam eva. क्षम्यताम्, it should be tat and yashah. पदद्वयम् अस्ति। क्षम्यताम्। Okay, padadvayam. So kasya or कीदृशं कीदृशं यशः तत् यशः। अत्र किञ्चित् यदा कदा वयं दृष्टवन्तः एकमेव पदं समाधाने वक्तुं न शक्नुमः। तत्र पदद्वयं वा पदत्रयं वा स्वीकर्तव्यम्। I think कीदृशं कीदृशं यशः यत् रक्ष्यं तत् शस्त्रेण तत् अशक्यरक्षम्। कस्य और केषां यशः न क्षिणोति शस्त्रभृताम्, एतत् वक्तुं शक्नुमः किल? So this is gone, this is gone, this is gone, this is gone. What is that? Yat raksham, tat ashakya raksham, and shastrena. So let's do yat raksham together and tat ashakya raksham together. Yeah, astu. शस्त्रभृतां किं न क्षिणोति यत् रक्ष्यम्। सत्यं, किं यशः न क्षिणोति यत् रक्ष्यं तत्, and then कीदृशं यशः न क्षिणोति अशक्य रक्षं यशः न क्षिणोति। केन अशक्य रक्षं? शस्त्रेण। So Mahodaya yashah is shastrabhitram yashah na kshinoti. So it's not shastrabhritam yashah na kshinoti. Tasmat na kshinoti. Then you have the whole shastrena raksham yad tad ashakya raksham. So tad तदपि कर्तुं शक्यते, तदपि कर्तुं शक्यते। अत्र केषां किमर्थम् अस्ति चेत् तत्र शस्त्रभृताम् इति षष्ठी बहुवचने अस्ति। whose pain does not reduce those who are those who possess the weapons ityartha. महोदय शस्त्रभृताम् अत्र
What is the meaning? Those Shashti Bahuvachanam asti kila, those who are possessing weapons. So their Yashaha is not reduced. So why are they why are they possessing weapons? In order to protect. Ila. That's the main purpose of having those. Rukmini Mahoday, कृपया mute करो तो. So those who possess weapons, their primary duty is to do raksha. So their fame is not reduced. So kim yashaha na kshinoti. What fame is not reduced? Yat raksham tat. So Dileepa's fame, for example, is, we have seen in a previous shloka also, Rakshita, hope is Smarati va shlokam. I think it's in the second or third shloka we saw. There it says one of the Visheshanas for Dileepa was Rakshita, Rakshakaha, something like that. Prajam Rakshasah or something. So this Raksha is used deliberately because Dileepa is feeling bad because he is unable to do the Rakshana of Nandini. So that is why the Simha says, Kim Yashaha Nakshinoti Yat Raksham Tat. So, Atra it's किञ्चित् अध्याहृतमस्ति अत्र. So that which needs to be protected, so the fame that comes from protecting that which needs to be protected ityartha. So Dileepa was famous for being a protector. So just by the padas in the shloka, it is a little confusing. So we have to take the adhyahruta padam. So yat raksham tat. So by protecting that which needs to be protected, the fame that comes from it, that will not reduce. Evam svikartavyam. So it will be Kidrisham Yashaha. अग्रे अस्ति किल कीदृशं अशक्य रक्षम. So that which is unable to be protected, the infamy that comes from being unable to protect. So there is lot of adhyahruta padani atra. This is a shloka, so it will be like that only. Mahoday, can we take like this Kidrisham Yasaha Nakshinoti Yat Rakshyam Tat Asakya Raksham? Everything together. स्वीकर्तुं शक्यते. If that is more easy to understand, तादृशं स्वीकर्तुं शक्यते. सत्यम्. एकवारं कक्षानन्तरं चिन्तयन्तु, अवगच्छन्ति. शनैः चिन्तयन्तु. अग्रे सरामः वा? अस्तु. अन्वयं करोतु महोदय, राजश्री महोदय. सः त्वं लज्जां विहाय निवर्तस्व. गुरोः भवान् गुरोः
दर्शितशिष्यभक्तिः अस्ति हाँ, भवान् सत्यं। यत् रक्ष्यं तत् यत् शस्त्रेण रक्ष्यं। रक्ष्यं हाँ, यत् शस्त्रेण रक्ष्यं तत् अशक्यरक्षं तत् so I will say something that will make it easy to understand. Yat shastrena raksham tat ashakya raksham bhavati chet shastrabhrutam yashah na न kshunoti. क्षिणोति Bhavati chet is adhyahritam. So if we add that, hopefully it will make the vakyam more clear. आम् आं महोदय अहम् अत्र योजयामि भवति चेत् Could we use the bhavati chet adhyahritam in the akanksha kramena? आमां कर्तुं शक्नुमः. Okay. See, that will make it much easier. Actually, meanings are not immediately, I'm not able to remember. So doing the Anvaya is becoming difficult. आम् अस्तु. अहं योजयिष्यामि. आकाङ्क्षाक्रमेण अपि योजयिष्यामि. तात्पर्यं तु पर्यायपदानि एव. श्लोकम् अवगतं वा? आं महोदय. It's a little confusing only. It's not straightforward. There's a lot of adhyahrita padani. Mahodaya, I have some prashna. पृच्छतु. In one place, you said there is a yat pratyaya. I forget where it is. I just wanted to know what kind of a pratyaya it is. It's a tadhita and also krudanta. We'll see about tadhita in the next class. Atra tadhita okay. pratyayam asti. Okay. Atra tu tadhita pratyayam asti. Okay. And the next one is, see, there is a Vedaha asti Shastra versus Astra. One of them is the Astra, which has a mantra associated, is Shastra, I think, Okay. or the other way. This is one has a mantra associated, and then so that is astra. That is the Astra. Okay. सत्यम्. अत्र एकम् अन्यं विषयम् अपि अस्माभिः ज्ञातव्यं. शस्त्रेण रक्ष्यम्. So why is this shastrena raksham important? Why is Kalidasa bringing the fact that it has to be protected through shastra? So the answer for that will come in the next shloka. Oh, okay. So tadanantaram kim bhavati एतत् श्रुत्वा सिंहस्य वाक्यं श्रुत्वा दिलीपस्य मनसः किञ्चितेव शान्तिः प्राप्नोति. शिवः एव वरं दत्तवान्, अतः अहम् अशक्तम् अभवत्. Therefore, अतः मम किमपि दोषः नास्ति, मम प्रयत्नदोषः नास्ति, मम शक्तेः दोषः अपि नास्ति. अतः एव अहं नन्दिन्याः रक्षणं न कर्तुं शक्तवान्. अनन्तरं सः चिन्तयति, यदि अहं शस्त्रस्य प्रयोगं न कर्तुं शक्नोमि चेत् कथं नन्दिन्याः रक्षणं करोमि. अहं सिंहस्य वाक्यं श्रुत्वा निर्गच्छामि, एतत्तु न भवति. अहं राजा अस्मि, एषा धेनुः मम गुरोः धेनुः अस्ति, गुरोः धनमपि अस्ति. अहं नन्दिनीं त्यक्त्वा गृहं न गन्तुं शक्नोमि.
एतत् चिन्तयित्वा सः पुनः चिन्तयति अहं शस्त्रस्य प्रयोगं न कर्तुं शक्नोमि अतः कथं नन्दिन्याः रक्षणं करोमि इति चिन्तयित्वा सः सिंहं वदति। हर्ष महोदय पठतु कृपया। स त्वं मदीयेन शरीरवृत्तिं देहेन निवर्तयितुं प्रसीद। दीनावसानौत्सुकबालवत्सा विसृज्य तां धेनुरियं महर्षेः। एतत् पदं पुनः पठतु। निवर्तयितुं निर्वर्तयितुं निर्वर्तयितुं प्रसीद। एतत् पदं दीनावसानोत्सुकबालवत्सा दीनावसानोत्सुकबालवत्सा सुख हलन्त नास्ति। दिन अवसान उत्सुक बालवत्सा दिनावसानोत्सुक बालवत्सा। पुनः वदतु। दीनावसानोत्सुकबालवत्सा आम्, विसृज्य तां धेनुरियं महर्षेः। विसृज्यतां वीण दीर्घन विसृज्यतां धेनुर् उकारान्त अपि ह्रस्वमस्ति। सम्पूर्णं पठतु। स त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद। दीनावसान उत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः। अत्र विसृज्यताम् एकमेव पदमस्ति, क्षम्यताम्। विसृज्यतां क्रियापदम्। स त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद। दिनावसानोत्सुकबालवत्सा विसृज्यतां धेनुरियं महर्षेः। दिलीपः चिन्तयित्वा नन्दिन्याः रक्षणं कथं करोमि इति चिन्तयित्वा सिंहं प्रति वदति। भवान् महोदय वदतु। विसृज्य तां धेनुम् अपि साधु एव। ओ ओ ओ विसृज्यताम्। ओके अस्तु अस्तु। अपगतम्। सो सः सिंहः वदति, क्षम्यतां, दिलीपः सिंहं प्रति वदति, सः त्वं निर्वर्तयितुं भवता बुभुक्षा अस्ति। बुभुक्षायाः निर्वर्तयितुं बुभुक्षां किं भोजनार्थं शरीरवृत्तिं शरीरस्य पोषणार्थं मदीयेन देहेन मम देहेन निर्वर्तयितुं प्रसीद। भवान् अनुग्रहं करोतु, मां खादतु। नन्दिन्याः स्थाने भवान् मम शरीरं खादयित्वा अनुग्रहं करोतु इति एकं वाक्यम्। अत्रापि वाक्यद्वयम् अस्ति। पुनः किं वदति सः दिलीपः? इयं धेनुः महर्षेः इयं धेनुः विसृज्यताम्। सो धेनुः धेनुं त्यजतु। कीदृशी धेनुः?
दिनावसानोत्सुक बालवत्सा अत्र वत्सा अस्ति वयं जानीमः नन्दिन्याः वत्सः अस्ति पुल्लिङ्ग अत्र वत्सा अस्ति अतः झटिति मनसि एकं विषयम् आगन्तव्यं किं कीदृशं पदमस्ति एतत् बहुव्रीहि समासः बहुव्रीहि बहुव्रीहि सायङ्काले बालवत्सः मातुः आगमनं पुनरागमनं आकाङ्क्षां करोति तादृश बालः यस्याः सन्ति अस्ति सा धेनुं त्यज इति सामान्य अर्थः पठतु महोदय महोदय पुनरेकवारं वदतु कीदृशं धेनुं दिन अवसान उत्सुक बाल वत्स पञ्चपदानि सन्ति दिन अवसान अवसान इत्युक्ते समाप्ते समाप्ते दिनस्य अवसानं दिनावसानं उत्सुक उत्सुक इत्युक्ते लुकिंग फॉरवर्ड उत्कण्ठितः दिनस्य अन्ते उत्कण्ठितः कः उत्कण्ठितः बालवत्सः उत्कण्ठितः तादृश बालः यस्याः सा धेनुः अस्तु so she who has a young baby boy who is looking forward with excitement at the end of the day for the return of the mother एवम् अर्थः परन्तु संस्कृते बहु सुन्दरं पदम् अस्ति आङ्ग्लभाषायां वक्तुं किञ्चित् कठिनम् अस्ति एकमेव पदम् उपयुज्य वक्तुं कठिनम् अत एव समासानां सुन्दरत्वं सौन्दर्यम् अवगतं वा श्लोकस्य सामान्य अर्थः सर्वेभ्यः हर्ष महोदय पठतु एकवारं त्वं बुभुक्ष निवारणार्थं मम शरीरं स्वीकुरु महर्षेः एषायाः धेनोः बालवत्सः मातुः प्रतीक्षां करोति अतः त्वां त्यज त्यज फलन्त नास्ति अत्र अवगतम् Is it त्वां त्यज त्वां नन्दिन्यां त्यज त्वया त्यज त्वया तां त्यज त्वया तां त्यज अस्तु त्वं त्यज त्वां न त्वया त्वया न साते तां ते ताः त्वं तां त्यज त्वं तां त्यज त्यज implies त्वं no it is a madhyama purusha ekavachana so त्वं त्यज कां त्यज तां त्यज धेनुं त्यज क्षम्यतां पदविच्छेदं करोतु महोदय ओके सः त्वं मदीयेन अत्र अहं न जानामि एकमेव पदम् एकमेव ओके शरीरवृत्तिं देहेन निर्वर्तयितुं इट्स् तुमुन् उपसर्गनि निर्वर्तयितुम् एकमेव पदम् सत्यं
प्रसीद हम्म, दिना अवसानः न न दिना समस्तपदम् अस्ति समस्तपदं हा, दीना अवसान हम्म, उत्सुक बाल वत्सा हा, दिन अवसान उत्सुक बाल वत्सा ऐ थिङ्क् वत्सा हा न न न वत्सा नन्दिन्याः विषये अस्ति स्त्रीलिङ्गपदमस्ति स्त्रीलिङ्गपदम् she whose child is looking forward to the mother at the end of the day एवम् ओके हा, महोदय हा, किन्तु कथं जानामि अत्र आकारान्त अस्ति वत्सा हा, विसर्गस्य लोप अपि सो हा, ऐ थिङ्क् अर्थं हा, ज्ञात्वा we can come to सत्यम् अर्थं ज्ञातव्यं सन्दर्भमपि ज्ञातव्यं सो किञ्चित् कथायाः अपि परिचयम् आवश्यकं कथायां आम् किम् अस्ति नन्दिन्याः एकः वत्सः अस्ति पुल्लिङ्गः वत्साः न सन्ति एकः न एव सन्ति वत्सः अस्ति अतः वत्सः परन्तु वत्सा अस्ति चेत् बहुव्रीहि इति ज्ञातुं शक्नुमः आम् विसृज्यतां धेनुः इयं सो इयं महर्षेः उत्तमं सः त्वं मदीयेन शरीरवृत्तिं देहेन निर्वर्तयितुं प्रसीद दिन अवसान उत्सुकबालता विसृज्यतां धेनुः इयं महर्षेः अत्रापि महर्षेः इति पदद्वयमस्ति अग्रे आम् पश्य सन्धिविच्छेदं करोतु त्वम् अनुस्वारसन्धि आम्, शरीरवृत्तिम् अपि अनुस्वारसन्धि आम्, निर्वर्तयितुम् अनुस्वारसन्धि दिन अवसान सवर्णदीर्घसन्धि आम्, अवसान उत्सुक गुणसन्धिः आम्, बालावस्था विसृज्यतां धेनु इयं विसर्गसन्धि रेफादेश आम्, महाऋषि महर्षि इट्स् गुणसन्धि गुणसन्धि कः नियमः न तत् न वृद्धिसन्धि नियमः महा आकारः रेफा रेफ रेफ आकार ऋकारान्त अस्ति चेत् रेफ अर् आगच्छति अर् आगच्छति गुणसन्धि वृद्धि गुणसन्धि गुण एव गुण वृद्धिसन्धौ ए औ ए ऐ ओ औ उत्तर गुणसन्धिः अत्रापि गुणसन्धिः सत्यं महर्षेः महर्षेः गुणसन्धिः आ प्लस ऋ विल् बि अर् सत्यं सः अत्र सः एतत् सर्वं दिलीपः वदति सः प्रसीद प्रसीद अनुग्रहं करोतु मम शरीरं खादित्वा अनुग्रहं करोतु सो सः हियर रेफर्स टू whom कुम्भोदर सिंहः सिंहः सो दकारान्त अत्रापि पश्यतु सः and त्वं both are used just like in the previous shloka so atrapi tvam prasida so that implies prasida is a madhyama purusha ekavachana padam त्वं प्रसीद सः कीदृशः त्वं सः त्वं बुभुक्षितः त्वम् अथवा नन्दिन्यां गृहीतः त्वं किमपि सो अत्रापि पुनः सः इति त्वम् इत्यस्य विवरणमस्ति त्वं सिंहः मदीयेन मदीयेन
So, मदीयेन अकारान्त पुल्लिंग मदीय शब्द तृतीया विभक्ति एकवचनम्। सत्यम्। अत्र अस्मद् शब्दस्य पुनः छ इति तद्धितप्रत्ययः अस्ति। अग्रिमसप्ताहे पश्यामः। दीपस्य शरीरवृत्तिं वृत्ति इट्स इकारांत पुल्लिंग और स्त्रीलिंग न जाने। ओके, सो अकारांत स्त्रीलिंग शरीर वृत्ति शब्द द्वितीया विभक्ति एकवचनम्। अत्र अर्थः कः? शरीर वृत्तिं शरीरस्य पोषणं पोषणं पोषणार्थं मम देहं खादतु इति अर्थः। इकारान्त स्त्रीलिंग शरीरवृत्ति द्वितीया विभक्ति एकवचनं देहपोषणं जीवनम् इति अर्थः। देहेन क्षम्यतां, देहेन अकारांत पुल्लिंग देह शब्द तृतीया विभक्ति एकवचनम्। अर्थः मम देहेन मम शरीरेण अत्र मम कायेन। उत्तमं। देह इति पदं पुल्लिङ्गे अस्ति, नपुंसकलिङ्गे अपि अस्ति। तृतीया एकवचनं शरीरेण अथवा कायेन। निर्वर्तयितुं इट्स तुमुन नि उपसर्ग आई थिंक वर्त धातु निच प्रत्यय तुमुनन्तमस्ति, अतः कीदृशं पदं? तुमुन् प्रत्यय अतः विभक्तिः अस्ति अव्ययम्। निवर्तयितुं साधयितुं। उत्तमम्। निर्वृत्त निच तुमुन् साधयितुम्। अग्रे प्रसीद प्रसीद आई थिंक इट्स क्रियापदं प्र उपसर्ग सिद्ध धातु सद धातुः लोट लकारः मध्यम पुरुष एकवचनम्। अर्थः प्रोसीड थिंक आगच्छ एंड आगच्छन्। अन्य कोऽपि जानाति वा? प्रसीद प्रोसीड अनुसरः अनुगृह्यति अनुगृहाण मध्यम पुरुष एकवचनं। एकं प्रसिद्धम् एके प्रसिद्धश्लोके अपि आगच्छति। प्रसीद प्रसीद मम भास्कर सूर्य नमस्कार सुप्रभातमध्ये वेङ्कटेश्वर सुप्रभाते अपि आगच्छति। प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ साधयितुं। प्रसीद अनुगृहाण अनुग्रहं करोतु इति अर्थः। मध्यमपुरुष एकवचन। दिन अवसान उत्सुक बालवत्सा कीदृशं? आकारांत स्त्रीलिंगम प्रथमा विभक्ति एकवचनम्। दिन अवसाने दिनस्य समाप्ते उत्कण्ठया वत्सः भवति। वत्सः मातु
माता यस्याः सा बालः अस्ति यस्याः सा यस्याः सा सो अत्र कस्य विषये अस्ति कस्याः विषये अस्ति नन्दी नन्दिन्याः नन्दिनी विषये उत्तमम् अवसानं समाप्तौ समापने विरामे अन्ते उत्सुकः उत्कण्ठितः सो दिनान्ते यस्याः वत्सः उत्कण्ठितः सा अथवा नन्दिनी विसृज्यताम् विसृज्यतां वि उपसर्ग सृज् धातुः विसृज्य ल्यप् प्रत्यय and क्रियापदमस्ति सृज् धातु but या अस्ति चेत् so it's not a ल्यप् न तां विसृज्यताम् it's षष्ठी विभक्ति बहुवचनं क्रियापदमस्ति कुरुताम् आत्मनेपदी अत्र कर्मणि लोट् अस्ति कर्मणि लोट् that's why आगच्छति सत्यम् अतः यकारः आगच्छति कर्मणि लोट् अस्ति मुच्यताम् लीव् इट् फ्री मे यू Leave it. इट् फ्री लीव् हर् फ्री मे यू सेट् हर् फ्री अथवा धेनोः उकारान्त स्त्रीलिङ्ग इयं महर्षेः so महर्षेः so it's षष्ठी विभक्ति उकारान्त इकारान्त ऋषि शब्द महर्षि शब्दः महर्षि शब्दः ओके उकार इकारान्त पुल्लिङ्ग महर्षि शब्दः षष्ठी विभक्ति एकवचनं वसिष्ठस्य अस्तु समासान् कुर्मः वा समयः अभवत् 10 निमिषाः एव आवश्यकं कर्तुं शक्यते वा झटिति कुर्मः सुलभः एव श्लोकः शरीरस्य वृत्तिं तं पुनः वदतु षष्ठी तत्पुरुष शरीरस्य वृत्तिः तं षष्ठी तत्पुरुष तां वृत्तिः इति स्त्रीलिङ्गपदमस्ति स्त्रीलिङ्ग दिनस्य अवसाने दिनावसाने अवसानं नपुंसकलिङ्गम् अवसानं दिनस्य अवसानं दिनावसानं उत्सुकः दिन अवसाने उत्सुकः दिनावसाने उत्सुकः सप्तमी तदनन्तरं दिनावसाने बालस्य वत्सा न वत्सा is for the samasta padam because it's a basuvrihi we said so it's vatsa उत्सुकः बालः विशेषण पूर्वपदं कर्मधारय दिन अवसान उत्सुकः बालः उत्सुक बालः यस्याः नो दिन अवसान उत्सुक बालः एकक्षणं you did these three dinavasana utsuka you did that idanim atra vatsa not as the samasta padam and bala is also there kimapi samasah asti va tatra vatsa atra samasta padena kasya vishaya asti vatsa वत्सानन्दिन्याः विषये अस्ति
न वत्सा नन्दिन्याः विषये अस्ति अत्र बाल अस्ति who is waiting at the end of the day with utkantha Vatsaha. and then bal Rukmini Mahodaya kripya mute karotu bala vatsa can we do a samasa there Balavassa. So Balaha Vatsaha Yasyaha. no. वत्सः बालः इति वत्सस्य विशेषणमस्ति वा so here it is talking about the description of the vatsa baby bala vatsaha so he's not just a child, he's a baby, days old baby. Balaha vatsaha, balavatsaha, kidrushah samad. Balavatsaha, it's a Visheshan Purvapada. Karmadhara. So, you did Dinavasano Utsukaha, and then you did Balavatsaha, but we need Vatsa as the ending in the Samastapada. Now do the Samasa for the entire thing. Dina Avasani. No Avasani. Dinavasano Utsukaha, you did these three, you come into one pada, then you don't do again Dinavasani and all that. Dina Utsukaha. Avasana Utsukaha Balavatsaha Yasyaha Sa. Satyam. Prathamam, I did the other way around. I did the Samasta Padam first. So, Dinavasanotsukaha Balavatsaha Yasyaha Sa Shashtyartha Samanadhikarana Bahuvrihi Tadanantaram Dinasya Avasanam Balavatsaha Balaha Vatsaha Visheshana Purvapada Dinavasane Utsukaha Dinavasano Utsukaha. Same, you did first and then did this. Okay. Mahodaya, पूर्वपद उत्तरपद किमस्ति प्रशांत महोदय विशेषण बालवत्सः उत्तरपद No, Vatsaha means a calf. Balaha is its description. Young, days old. Rukmini Mahodaya, Vadat. is that the same as Balascha Asau Vatsaha? Karmadhareha. Satyam. Karmadhareha. Balaha cha asau yeshaha vatsaha cha. Maharushehe. No? Vadat. Mahan Rushi he Tasya Visheshan Purvapada Karmadharaya. Satyam. झटिति प्रश्नान् पृच्छतु अत्र क्रियापदद्वयमस्ति प्रसीद विसृज्यताम् अत्रापि वाक्यद्वयमस्ति इट्स् इक्वली स्प्लिट कः प्रसीद त्वं प्रसीद कीदृशः त्वं सः त्वं किं कर्तुं प्रसीदः निर्वर्तयितुं प्रसीदः प्रसीद केन निर्वर्तयितुं प्रसीद देहेन और मदीयेन किं मदीयेन will be the visheshana to dehena so कीदृशेन देहेन मदीयेन देहेन मम देहेन इत्यर्थः
किं किं निवर्तयितुं प्रसीद शरीरवृत्तिं निर्वर्तयितुं निर्वर्तयितुं प्रसीद। सत्यं कः प्रसीद त्वं प्रसीद कीदृशः त्वं सः त्वं किं कर्तुं प्रसीद निर्वर्तयितुं प्रसीद किं निर्वर्तयितुं सो टु satisfy what शरीरवृत्तिम् इत्युक्ते बुभुक्षां निर्वर्तयितुम् एवम् अर्थः येन निर्वर्तयितुं देहेन कीदृशेन देहेन मदीयेन देहेन कस्य देहेन अपि साधु वा न न क्रियाविभक्तौ अस्ति किल ओ ओके विसृज्यतां सृज्यताम् का विसृज्यतां धेनुः न सत्यं सत्यं विसृज्यतां कर्मणि लोट् अस्ति अहं का विसृज्यतां धेनुः विसृज्यतामेव सत्यं कीदृशी धेनुः इयं धेनुः सत्यं पुनः कीदृशी धेनुः दिन अवसान उत्सुक बालवत्सा धेनुः समं कस्य धेनुः विसृजतां महाऋषेः धेनुः महर्षेः धेनुः उत्तमं का विसृज्यतां का विसृज्यतां धेनुः विसृज्यतां कीदृशी धेनुः इयं धेनुः पुनः कीदृशी धेनुः दिनावसान उत्सुक बालवत्सा धेनुः कस्य धेनुः महर्षेः धेनुः का विसृजतां so it is prathama vibhakti because it's a karmani अन्वयं करोतु वाक्यं स त्वं मदीयेन देहेन शरीरवृत्तिं निर्वर्तयितुं प्रसीद इयं महाऋषेः धेनुं दिन अवसान उत्सुक बालवत्सा विसृज्यताम् अत्र इयं दिनावसानोत्सुक बालवत्सा धेनुः महर्षेः धेनुः विसृज्यता जनरली पुट द विशेषण बिफोर महर्षेः इयं दिनावसानोत्सुक बालवत्सा धेनुः so this visheshanam and this visheshanam go before this vishesha तावत् अवगतं वा सर्वेभ्यः सुलभम् अस्ति किल एषः प्रशान्त् महोदय अवगतं वा रोहिणी महोदय प्रश्नः अस्ति वा न महोदय न अवगतं वा आम् आम् राजश्री महोदय अस्तु समापयामः तदनन्तरं चर्चां कुर्मः राजश्री महोदय मङ्गलश्लोकान् करोतु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ धन्यवादः धन्यवादाः सर्वेभ्यः धन्यवादः